नमो भगवते वासुदेवाय। तृतीयस्कन्धः अध पञ्चविंशतितमोऽध्यायः। शौनक उवाच। कपिलस्तत्त्वसङ्ख्याता भगवानात्ममायया जातः स्वयमजः साक्षात् आत्मप्रज्ञपत्नये नृणां। न ह्यस्य वर्ष्मणः पुंसां वरिणः सर्वयोगिनां विश्रुतौ श्रुतदेवस्य भूरि तृप्यन्ति मे सवः। यद्यद्विदत्ते भगवान् स्वच्छन्दात्मात्ममायया तानि मे श्रद्दधानस्य कीर्तनन्यान्यनुकीर्तय। सूत उवाच। द्वैपायनः सकस्त्वेवं मैत्रेयो भगवांस्तथा प्राहेदं विदुरं प्रीद आन्वीक्षिक्यां प्रचोदितः। मैत्रेय उवाच। पितरिप्रस्थितेरण्यं मातुप्रियचिकीर्षया तस्मिन् बिन्दुसरे वासीत् भगवान् कपिलः किल। तमासीनमकर्माणं तत्त्वमार्गाग्रदर्शनं स्वसुदं देवहूत्याः दातुः संस्मरति वचः। देवकुतिरुवाच। निर्विण्णानितरां भूमन् सदिन्द्रियदर्शनात् येन सम्भाव्यमानेन प्रपन्नान्तं तमप्रभो तस्य त्वं तमसोऽन्धस्य दुष्पारस्याद्यपारगं सच्चक्षुर्जन्मनामन्दे लब्धं ने त्वदनुग्रहात्। य आद्यो भगवान् पुंसाम् ईश्वरो वै भवान् किल। लोकस्य तमसान्धस्य चक्षुसूर्य इवोदितः अदमे देव सम्मोहम् अपाक्रष्टुं त्वमर्हसि। योऽवग्रहोऽहं मे मेद् इत्येस्मिन् योजितस्त्वया तं त्वागताहं शरणं शरण्यं स्वभृत्यः संसारदरो कुठारं जिज्ञासयाकं प्रकृते पुरुषस्य नमामि सन्धर्मं विदां वरिष्ठं। मैत्रेय उवाच। इति स्वमाधुर्निरवध्यमीप्सितं निशम्य पुंसामपवर्गवर्धनं धियाभिनन्द्यात्मवदां सदां गतिर्बभाष ईशल्स्मितशोभिताननः। श्रीभगवानुवाच। योग आध्यात्मिक पुंसां मदो निःश्रेयसाय मे अत्यन्तोपरतित्यत्य दुःखस्य च सुखस्य च तमिमं ते प्रवक्ष्यामि यमवोजं पुनारखे। ऋषीणां श्रोतुकामानां योगं सर्वाङ्गनैपुणं चेदखल्वस्य बन्धाय मुक्तये चात्मनो मतं गुणेषु सक्तं बन्धाय रदं वा पुंसि मुक्तये। अहं मम अभिमानोऽथैः कामलोभादिभिर्मलैः पीदं यदा मनःशुद्धं दुःखम् असुखं समं तदा पुरुष आत्मानं केवलं प्रकृते परं निरन्तरं स्वयं ज्योतिरणिमानमखण्डितं ज्ञानवैराग्ययुक्तेन भक्तियुक्तेन चात्मना परिपश्यत्युदासीनं प्रकृतिं च हतौ च सं न युज्यमानया भक्त्या भगवत्यखिलात्मनि सदृशोऽस्ति शिवः पन्था योगिनां ब्रह्मसिद्धये प्रसङ्गमजरं पाशम् आत्मनः कवयो विदुः स एव साधुषु कृतो मोक्षद्वारम् अपावृतं तितिक्षवकारुणिकाः सुहृदः सर्वदेहिनाम् अजातशत्रवशान्दासात् अधवः साधुभूषणाः मय्यनन्येन भावेन भक्तिं कुर्वन्ति ये दृढां मल्कृते त्यक्तकर्माण त्यक्तस्वजनबान्धवाः मदाश्रया कदा मृष्टाः शृण्वन्ति कथयन्ति च तबन्ति विविधास्ताः नैतात्मगतचेतसः त एते खादवत्स्वाधि सर्वसङ्गविवर्जिताः सङ्गस्तेष्वदते प्रार्थ्य सङ्गदोषकराहिते सदा प्रसङ्गात्मवीर्यसंविदो भवन्ति हृत्कर्णसायना कदाः तज्जोषणाद्वाश प्रवर्गप्रवर्तनि श्रद्धारधिर्भक्तिरनुक्रमिष्यति भक्त्या पुन्माजादविराग ऐन्द्रिया दृष्टश्रुतान्मन्द्रच्छनानुचिन्तया चित्तस्य यत्तो ग्रहणे योगयुक्तो यदिष्यते ऋतुविज्योगमार्गैः असेवयायं प्रकृतेर्गुणाननां जज्ञानेन वैराग्यविजृम्भितेन योगेन मय्यर्पितया च भक्त्या मां प्रत्यगात्मानमिहावरुन्धे। देवहूतिरुवाच।
काचित् त्वय्युचिता भक्तिः कीदृशी मम गोचरा यया पदन्ते निर्वाणम् अञ्जसानाश्वनामहं यो योगो भगवद्बाणो निर्वाणात्मं त्वयोदितः कीदृशः कति चाज्ञानि यदस्तत्त्वावबोधनं तदेत्मन्मे विजानीहि यदाहं मन्ददीर्घरे सुखं बुद्ध्येय दुर्बोधं योषा भवदनुग्रहात् मैत्रेय उवाच विदित्वार्थं कपिलो मारुतिरुद्धं जातस्नेहो यत्र तन्वाभिजातः तत्त्वान्मायं यत् प्रवदन्ति साङ्ख्यं प्रोवाच वै भक्तिविधानयोगं श्रीभगवानुवाच देवानां गुणलिङ्गानाम् अनुश्रविककर्मणां सत्त्व एवैकमनसो वृत्तिस्वाभाविकी तु या अनिमित्ता भगवती भक्तिसिद्धेर्गरीयसी जरयत्याशु या कोशं निगीर्णमनलो यथा नैकात्मतां मे स्पृहन्ति केचिन् मत्प्रातः सेवाभिरदा महीदाः ये न्योन्यतो भागवता प्रसज्य सभाजयन्ते मम पौरुषाणि पश्यन्ति ते मे रुचिचारणं वसन्तः प्रसन्नवक्त्रारुणलोचनानि रूपाणि दिव्यानि वरप्रदानि सागं वाचं स्पृहणीयां वदन्ति तैर्दर्शनीया वयवैदुराद विलासः सेक्षितवामसूक्तैः हृदात्मनो हृदपाणाश्च भक्ति अनिच्छतो मे गणिमित्वं प्रयुक्ते अधो विभूतिं मम माया विनस्ता ऐश्वर्यमृष्टाङ्गमनुप्रवृत्तं श्रियं भागवतीं वा स्पृहयन्ति भद्रां परस्य मे तेष्णुवते तु लोके नः कर्हिचिन्म पराशान्तरूपे नक्ष्यन्ति नो मे निमिषो लेडिहेतिः येषामहं प्रिय आत्मा सुतश्च सखा गुरुसुहृदो देवमिष्टम् इमं लोकं तदैवाम् उत्मात्मनामुभयं यानिनम् आत्मानमयुज्ये चेहरेः राहः पवशो गृहाः विसृज्य सर्वानन्यांश्च मामेवं विश्वतो मुखं भज्यन्ति नन्यया भक्त्या तान् मृत्योरतिपारये नान्यत्र मद्भगवतः प्रधानपुरुषेश्वरात् आत्मनः सर्वभूतानां भयं तीव्रं निवर्तते मद्भयाद्वादिवातोऽयं सूर्यस्तप्तपदि मद्भयात् पर्श्यतीन्द्रो दत्तहत्यगिर्मृत्युञ्जरति मद्भयात् ज्ञानवैराग्ययुक्तेन भक्तियोगेन योगिनः क्षेमाय पादमूलं मे प्रविशन्त्य कुतो भयम् एतावानेव लोकेऽस्मिन् पुंसां निःश्रेयसोदयः तीव्रेण भक्तियोगेन मनोमय्यर्पितं स्थिरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेयोपाख्यान पञ्चविंशतितमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा नारायण अखिल गुरु भगवन् नमस्ते।